ओके। अतः इदानीं शुकाचार्यः वदति एतावान् साङ्ख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसाम् अन्ते नारायणस्मृतिः। एतावान् एतदेव सर्ववेदपुराणेषु तात्पर्येण प्रतिपादितम् इति उच्यते। सर्वशास्त्रपुराणादिषु किम् उक्तम्? जन्मनः सार्थक्यं कदा भवति? जन्म यद्वर्तते तस्य लाभः केन भवति? एतत् सर्वम् उच्यते इदानीम्। एतावान् साङ्ख्ययोगाभ्याम् अन्ते अर्थात् अस्माकम् अन्त्यकाले मरणकाले यथा श्रीनारायणस्मरणं स्यात् तथा शास्त्राभ्यासः विः कर्तव्यः। शास्त्राभ्यासः कथं कर्तव्यः? येन कृतेन शास्त्राभ्यासेन अस्माकं मरणकाले भगवत्स्मृतिः आगच्छति तथा अस्माभिः शास्त्रस्य अध्ययनं करणीयम् इति उच्यते। एतावान् इति साङ्ख्यशास्त्रोक्तसाङ्ख्येन, साङ्ख्येन इत्यस्य तत्त्वज्ञानेन इत्यर्थः। साङ्ख्यशास्त्रोक्तसाङ्ख्येन अर्थात् तत्त्वज्ञानेन, योगशास्त्रोक्त भगवत्पूजादि योग अनुष्ठानेन, साङ्ख्ययोगाभ्याम् इति वर्तते। साङ्ख्यं नाम तत्त्वज्ञानं, योगो नाम अत्र Ладно, योगशास्त्र भगवत्पूजादि योग надо अनुष्ठान। было отдать, наверное. Здравствуйте. А чье это осталось? Не... А еще эти второго? Два было. न श्रूयते पद्मावती? आचार्य इदानीं श्रूयते, कृपया वदतु। योग अनुष्ठानेन तथा स्वधर्मपरिनिष्ठया इति वर्तते। स्वस्वविहित वर्णाश्रमोक्त स्वधर्म अनुष्ठानेन च अन्ते मरणकाले रेतावान् साङ्ख्ययोगाभ्यां स्वधर्मपरिनिष्ठया अन्ते अर्थात् मरणकाले नारायणस्मृतिः, भगवतः नारायणस्य स्मरणम् अस्माकम् अन्त्यकाले अवश्यं भवेत् इति उच्यते। इति यावान् एतावान् एव इयानेव, दिस् मच्, एतावान् एव इयानेव, दिस् मच् पुंसां परः उत्कृष्टः जन्मलाभः। जन्मनः लाभः कः इति चेत् एतावनेव लाभः। एतावान् नाम अस्माकं मरणकाले भगवत्स्मृतिः कथमपि आगच्छेत्। नैव आजीवपर्यन्तं मया शास्त्रस्य अध्ययनं कृतम् इति चेत् येन कृतेन शास्त्राध्ययनेन भगवत्स्मरणम् अन्त्यकाले यदि भवति तर्हि शास्त्रज्ञानस्य सार्थक्यम्। यदि शास्त्रज्ञानं बहुधा अधीतं पाठितं प्रवचनं कृतम् इत्यादिकं सर्वमपि कृतं कारितं च, परन्तु अन्त्यकाले अस्माकं नारायणस्मरणं यदि न भवति तर्हि अस्माभिः एतावत् कालपर्यन्तं शास्त्राभ्यासः सम्यक् न कृतः, प्रवचनादिकं न कृतम्, अध्ययन अध्यापनादिकं न कृतम् इत्येव अर्थः। कदा अस्माभिः समीचीनतया शास्त्राध्ययन अध्यापन अभ्यासादिकम् अस्माभिः कृतम् इत्यस्य मापकं किम् इति चेत् यदि अन्त्यकाले भगवतः नारायणस्य यदि स्मरणं भवति तर्हि जन्मनः लाभः। अस्माभिः एतद् मानवजन्म यत् अस्माभिः
प्राप्तं वर्तते तस्य जन्मनः अयमेव लाभः इति उच्यते। अतः पद्मावती आलोचयतु, अयं श्लोकः अत्यन्तं प्रमुखः। अयं श्लोकः एतावान् साङ्ख्ययोगाभ्यां स्वधर्मपरिनिष्ठया जन्मलाभः परः पुंसाम् अन्ते नारायणस्मृतिः। अतः वेदादिशास्त्रेषु म्रियमाणेन सर्वथा नारायणस्मरणमेव कर्तव्यम्। एवञ्च परीक्षित् अवदत्, किमवदत् परीक्षित्, इदानीं मम मरणकालः सन्निहितः, इदानीं मया किं कर्तव्यम् इति प्रश्नं पृष्टवान्। तस्य किमुत्तरं दत्तं शुकाचार्यैः? यदि मरणकालः सन्निहितो भवति तर्हि अवश्यं नारायणः स्मर्तव्यः, नारायणस्य स्मरणं भवेत्। अतः इस्कान् मध्ये वा अन्यत्र वा नारायणस्य स्मरणं भवेत् इति दृष्ट्या किं क्रियते इति चेत् हरे राम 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 हरे हरे, हरे कृष्ण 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 हरे हरे इति जपः क्रियते। अनेन जपेन अन्त्यकाले नारायणस्मरणम् आगच्छति इति न। नारायणस्मरणं कदा भवति? अन्त्यकाले तत्सर्वं विस्मरति। एतादृशरूपेण श्लोकः बहुधा उक्तः, अनेन किमपि न भवति। नारायणस्मरणं कदा भवति? यदा भागवतस्य श्रवणं क्रियते तर्हि अनुक्षणम् ओहो अर्जुनं ररक्ष, कः? श्रीकृष्णः। रुक्मिणीविवाहः केन कृतः? श्रीकृष्णेन। इति भागवतकथाश्रवणेन पुनः पुनः श्रीकृष्णस्य स्मरणं भवति। अतः सर्वदा किं करणीयम् इति चेत् भागवतादिकथा श्रवणीया। अतः इदानीं शुकाचार्यैः किं कृतं? परीक्षित् राजा अवोचत्। किम् अवोचत्? सः उवाच, किम् उवाच? इदानीं मम तक्षकः मां प्रति आगत्य दशति, मम इदानीं मरणकालः सन्निहितः, मया किं कर्तव्यं? भवद्भिः वक्तव्यं, तथैव अहं करोमि, अनुसरामि इति उक्तवान्। अतः शुकाचार्यैः किं कृतं? तदानीं नैव श्रीकृष्णस्य मन्त्रस्य जपं करोतु इति नोक्तवान्, किन्तु श्रीमद्भागवतस्य स्मरणं करणीयं, भागवतकथा श्रोतव्या इति दृष्ट्या स्वयं शुकाचार्यः अत्र स्थित्वा समग्रं भागवतं श्रावयामास। पूर्णरूपेण समग्रं भागवतं परीक्षित् राजानम् उद्दिश्य श्रावयामास। अन्ये ऋषयः तत्रैव स्थित्वा तेपि अशृण्वन्, अतः शुश्रूः सर्वे। अतः अन्त्यकाले किं करणीयं? श्रीमद्भागवतकथायाः श्रवणं करणीयम् इति वर्तते। अतः तदेव उच्यते, जन्मलाभः परं पुंसाम् अन्ते नारायणस्मृतिः। नारायणस्य स्मरणं करणीयं। स्मरणं कथं भवति? कथायाः श्रवणेन पुनः पुनः कथायाम् अस्माकम् अभिरुचिः भवति, कथा पुनः श्रीकृष्णस्य सम्बन्धिनी भवति, एवञ्च श्रीकृष्णस्य स्मरणम् अस्माकं जायते। अतः अन्त्यकाले वा सर्वदा वा श्रीमद्भागवतकथायाः श्रवणम् अस्माभिः करणीयम् इति उच्यते। प्रायेण मुनयो राजन् निवृत्ताः विधिनिषेधतः नैर्गुण्यस्ता रमन्ते स्म गुणानुकथने हरे। अतः एतदुच्यते इदानीं सर्वथा नारायणश्रवणादिकार्यम् इत्यत्र कैमुत्यन्यायम् उच्यते। इदानीं किमुत इति उच्यते। प्रायेण
मुनयः मननशीलाः स्वस्वयोग्य ज्ञानवन्तः मुनयः विधिनिषेधाभ्यां निवृत्ताः विधिमपि नानुसरन्ति निषेधं निषेधः वेदेषु निषेधत्वेन यदुक्तं तत्रापि मनः न कुर्वन्ति निवृत्ताः निर्गुणः भगवान् निर्गुणः कः भगवान् एव कथं निर्गुणत्वं सत्वगुण रजोगुण तमोगुणाभ्यां रहितः कः भगवान् श्रीकृष्णः अतः निर्गुणः इत्युच्यते तेन दीयमानत्वात् तत्सम्बन्ध निर्वाणं तत्स्थाः मुक्ताः हरेः गुणानुकथने रमन्ते तदेव उच्यते प्रायेण मुनयः राजन् विधिनिषेधतः निवृत्ताः सन्तः नैर्गुण्यस्ताः नैर्गुण्यस्ताः इत्यस्य निर्गुणः कः सत्वगुण रजोगुण तमोगुण रहितः भगवान् हरिः विष्णुः श्रीकृष्णः तत्र स्थिताः अर्थात् तत्सम्बन्धी निर्वाणं तस्थाः अर्थात् मुक्ताः इत्यर्थः मुक्तिं गताः हरेः गुणानुकथने रमन्ते हरेः ये गुणाः सन्ति औदार्य सौन्दर्यादि गुणाः सन्ति तेषां गुणानां कथने ते रमन्ते तत्रैव सन्तोषं ते अनुभवन्ति अर्थात् पुनः पुनः गुणान् स्मारं स्मारं कथयन्तः इत्यस्मिन्नर्थे स्म इति पदम् अत्र प्रयुक्तं वर्तते एवञ्च कदाचित् ध्यानमपि कुर्वन्ति ध्यानं नाम किं निरन्तरस्मृतिः निरन्तरभगवत्स्मरणमेव ध्यानं भवति स्मरणं निरन्तरस्मरणं कर्तव्यं तदेव ध्यानं भवति खण्डस्मृतिः धारणा स्यात् अखण्ड ध्यानमुच्यते खण्डस्मृतिः नाम इदानीं श्रीकृष्णस्य स्मरणं कृतं किञ्चित् कालं विहाय पुनः श्रीकृष्णस्य स्मरणं कृतं पुनः श्रीकृष्णस्य स्मरणं कृतम् एवं क्रियते चेत् तद्धारणा इत्युच्यते इति एकः अर्थः धारणा इत्यस्य अपरः अर्थः कः चतुर्दश लोकात्मकः वर्तते अयं ब्रह्माण्डः तादृश ब्रह्माण्डः ब्रह्माण्डं यद्वर्तते तद्ब्रह्माण्डं भगवतः शरीरं भवति एवञ्च भगवत् शरीरं पूर्णरूपेण न स्मरन्ति किञ्चित् किञ्चित् स्मरणं कुर्वन्ति अर्थात् एकैकम् अवयवं स्वीकृत्य भगवतः एकैकं भागं स्वीकृत्य यदि स्मरणं क्रियते स्मृतिर्जायते तर्हि सा स्मृतिः धारणा इत्युच्यते यदि पूर्णरूपेण भगवत् शरीरस्य स्मरणं क्रियते तर्हि तद्ध्यानं भवति इति अपरं व्याख्यानमपि वर्तते अतः प्रायेण मुनयो राजन्निवृत्ता विधिनिषेधः नैर्गुण्यस्थाः रमन्ते गुणा हरेः गुणानुकथने रमन्ते इत्यर्थः अतः ज्ञानार्थिभिः हरिगुण श्रवणादि कार्यम् इति किं वाच्यम् अतः ये मुक्ताः सन्ति तेपि मुक्तिमध्ये किं कुर्वन्ति निरन्तरं भगवत्कथां शृण्वन्ति श्रावयन्ति भगवत्कथायां निरताः रताः भवन्ति मुक्तौ एव इयम् अवस्था वर्तते चेत् किं वक्तव्यम् अत्र भगवत्कथा श्रोतव्या इति किं वक्तव्यम् इति कैमुत्यन्यायेन उच्यते अतः
ज्ञानार्थिभिः अवश्यं भगवत् स्मरणं करणीयम्। भगवत् स्मरणार्थम् अपरोक्षज्ञानार्थं भागवतादिकथा श्रोतव्या इति अत्र उच्यते। एतदुक्त्वा शुकाचार्यः वदति, अतः अहमपि किं कृतवान्? इदं भागवतं नाम पुराणं ब्रह्मसंहितम् अधीतवान् द्वापरादो पितृद्वैपायनादहम् इत्युक्तवान्। अत एव अहमपि किं कृतवान्? इदं भागवतं नाम पुराणम्, इदं भागवतं पुराणं ब्रह्मसंहितम्, अर्थात् ब्रह्म इत्यस्य वेद इत्यर्थः। वेदतुल्यं, वेदसमानं, वेदसदृशम् इदं भागवतम्। न केवलं यत्किमपि किञ्चित् पुराणम् इति न मन्तव्यम्। इदं भागवतं साक्षात् वेदसदृशं वर्तते। वेदे ये अर्थाः प्रतिपादिताः ते सर्वेपि अर्थाः भागवते अस्माकम् उपलभ्यन्ते। अतः वेदसादृश्यं वर्तते अस्य भागवतस्य। इदं भागवतं नाम पुराणं ब्रह्मसंहितम्। भागवतप्रतिपाद्यमर्थं तदेव उच्यते। बुद्धिसन्निहितत्वम् इदम् इति उच्यते। ब्रह्मसंहितम् इत्यस्य किम् अर्थः? वेदसमम्, तदर्थव्याख्यानरूपत्वात्। वेदार्थस्य व्याख्यानमेव अत्र क्रियते। अतः वेदतुल्यत्वं वर्तते भागवतस्य। अतः अहं द्वापरादौ, द्वापरस्य आदिभागे इति नार्थः। यतः वेदव्यासः द्वापरस्य अन्त्यभागे एव अवतारं कृतवान्। स एव वेदव्यासः भगवान्, स एव भागवतं रचयामास। कदा रचयामास? द्वापरयुगस्य अन्त्यकाले। अतः द्वापरादौ इति अत्र वर्तते। भागवते एव उक्तं द्वापरादौ इति। द्वापरादौ इति कः उक्तवान्? अयमेव व्यासः द्वापरादौ इति उक्तवान्। एवञ्च द्वापरादौ इत्यस्य कथम् अर्थः? द्वापरस्य आदौ इति नार्थः। द्वापरे आदौ इत्यर्थः। द्वापरे युगे आदौ नाम कृष्णावतारापेक्षया आदौ इत्यर्थः। अतः आचार्यैः एतदुच्यते। कृष्णावतारापेक्षया द्वापरे आदौ च, कृष्णावतारापेक्षया द्वापरे युगे एव, कृष्णावतारापेक्षया पूर्वमेव भगवान् श्री वेदव्यासः अवततार। अवतारानन्तरम् एव श्रीमद्भागवतं रचयामास। न तु द्वापरस्य आदौ, द्वापरयुगस्य आदौ वेदव्यासः एव नासीत्, तेन भागवतं नैव रचितम्। एवं कथं श्रोष्यति अयं शुकाचार्यः? श्रोतुमेव न शक्नोति। अतः द्वापरादौ इत्यस्य द्वापरे आदौ इत्यर्थः। व्यासः 600 वर्षीयः धृतराष्ट्रम् अजीजनत् इति वचनं वर्तते। कदा वेदव्यासस्य अवतारः? द्वापरयुगस्य आदौ एव अवतारः सञ्जातो वा? नैव। व्यासः 600 वर्षीयः। वेदव्यासस्य यदा 600 वर्षम् अतीतं तदानीं धृतराष्ट्रः समुत्पन्नः इत्युक्तम्। एवञ्च धृतराष्ट्रः कदा समुत्पन्नः? द्वापरस्य अन्त्यभागे, अन्तिमभागे। अतः द्वापरादौ इत्यस्य द्वापरे कृष्णावतार अपेक्षया आदौ इत्यर्थः स्वीकरणीयः। वचनात् द्वापरान्ते भारतकथा प्रवृत्तिकथनाच्च। एवञ्च भारतकथायाः कदा प्रवृत्तिः? द्वापरस्य अन्त्यभागे एव। अतः द्वापरस्य आदिभागे
भारतकथापि न प्रवृत्ता महाभारतसम्बद्धा या कथा वर्तते अस्माभिः या कथा श्रुता वर्तते ज्ञाता वर्तते सा कथा कदा प्रवृत्ता द्वापरस्य अन्त्यभागे एव अन्तिमभागे एव अतः इदं भागवतं नाम पुराणं ब्रह्मसंहितम् अधीतवान् द्वापरादो पितृद्वैपायनादहम् इति स्पष्टम् उवाच शुकाचार्यः परिनिष्ठितोऽपि नैर्गुण्य उत्तमश्लोकलीलया गृहीतचेतारादर्श आख्यानं यदधीतवान् एतदपि उच्यते अन्वस्तु चितप्रज्ञया कृतकृत्यस्य भवतः भागवताध्ययनं किमर्थम् इति प्रश्नस्य इदानीम् उत्तरम् उच्यते शुकाचार्यः उक्तवान् सर्वदा भगवत्स्मरणार्थं श्रीमद्भागवतस्य अध्ययनम् अध्यापनं भागवतकथायाः श्रवणं करणीयम् इत्युक्तवान् अनन्तरं शुकाचार्यः किमुक्तवान् अत एव मयापि मम पितुः सकाशात् समग्रं भागवतम् अहम् अश्रौषम् इति उवाच शुकाचार्यः तदुपरि अयं प्रश्नः नैव येषाम् अपरोक्षज्ञानं नास्ति इदानीम् अस्माकं भगवदपरोक्षज्ञानं नास्ति अतः भागवतकथा अस्माभिः श्रोतव्या भवति तत् समीचीनं परन्तु शुकाचार्यस्य अपरोक्षज्ञानं सुनिश्चितं वर्तते एवञ्च अपरोक्षज्ञानं वर्तते चेत् कुतो वा श्रीमद्भागवतकथायाः श्रवणं तेन शुकेन व्याससकाशात् तेन शुकेन कृतं कुतः भागवतकथायाः श्रवणं यतः भागवतकथाश्रवणेन किं भवति अपरोक्षज्ञानं भवति अपरोक्षज्ञानेन किं भवति मुक्तिः भवति एवञ्च अपरोक्षज्ञानं सञ्जातं शुकाचार्यस्य अथापि श्रीमद्भागवतस्य श्रवणं तेन कुतो वा कृतम् इति चेत् उच्यते यतः सः स्थितप्रज्ञः वर्तते स्थितप्रज्ञस्य का भाषा इति इत्यादिकम् उक्तम् एवञ्च स्थितप्रज्ञस्य कृतकृत्यस्य भवतः भगवत् भागवतस्य अध्ययनं किमर्थम् इति चेत् तदुच्यते परिनिष्ठितोऽपि नैर्गुण्य उत्तमश्लोकलीलया गृहीतचेताः राजर्ष आख्यानं यदधीतवान् अतः सः वदति नैर्गुण्ये अत्र वर्तते नैर्गुण्य उत्तमश्लोकलीलया नैर्गुण्ये अर्थात् नैर्गुण्य निर्गुणः कः भगवान् एव नैर्गुण्ये भगवत्सम्बन्धिनी मुक्तिः नैर्गुण्ये नाम मुक्तौ इत्यर्थः मुक्तौ परिनिष्ठितोऽपि अर्थात् शुकाचार्यस्य मुक्तिः भवति इति निश्चयः वर्तते निश्चितवानपि मम मोक्षः भवत्येव इति निश्चयः निश्चितिः शुकाचार्यस्य आसीत् वा न वा आसीत् निश्चितवान् सः शुकाचार्यः अथापि किं कृतवान् शुकाचार्यः निश्चितवानपि उदरं संशयप्रोक्तः परिनिष्ठा विनिश्चयः परिनिष्ठा इत्यस्य विनिश्चयः इति कुतः अर्थः इति चेत् तदुक्तम् उदरं संशयप्रोक्तः कदाचित् उदरम् इति उच्यते अथवा अदरम् इति उच्यते अतः अदरं नाम अथवा उदरं नाम उदरः इति वर्तते उदरं नाम संशयः इत्यर्थः परिनिष्ठा नाम निश्चयः इत्यर्थः कथमनेन अस्य परिहारः आयातः कुतो वा भागवतस्य श्रवणं शुकाचार्येण कृतम्
इति प्रश्नः कृतः। तस्य प्रश्नस्य इदानीम् उत्तरं लब्धं वा इति चेत् उपलब्धम् इत्युच्यते। उत्तमश्लोकलीलया नैर्गण्ये परिनिष्ठितेऽपि यस्य मुक्तिः अवश्यं भाविनी वर्तते तथापि उत्तमश्लोकलीलया उत्तमश्लोकः उत्तमकीर्तिः телефон здесь остался. उत्तमकीर्तिः कुत्र वर्तते कस्मिन् वर्तते श्रीकृष्णे एवञ्च उत्तमश्लोकलीलया गृहीतचेताः उत्तमश्लोकस्य श्रीकृष्णस्य लीलया गृहीतचेताः तत्रैव आसक्तमनाः अयं राजा वर्तते राजर्षे आख्यानं यदधीतवान् अतः पुनः पुनः श्रीमद्भागवतस्य अध्ययनं सः कृतवान्। कुतः कृतवान् नाम तदेव उत्तरम् उत्तमश्लोकलीलया। उत्तमश्लोकः कः श्रीकृष्णः तस्य लीलया तत्कथा श्रवणेन अत्यधिक आनन्दः जायते इति भावनया यद्यपि शुकाचार्यस्य मुक्तिः विनिश्चिता वर्तते अथापि श्रीकृष्णस्य कथायाम् अत्यन्तम् अनुरक्तः। कुतः अनुरक्तः किं प्रयोजनं तेन इति चेत् नैव कथायाः श्रवणमेव आनन्दः श्रवणेन च आनन्दः अत्यधिकः आनन्दः भवति। अतः वारं वारं श्रीकृष्णस्य कथायाम् एव सः अनुरक्तः इति उच्यते। हरे नमः। श्रीकृष्णार्पणमस्तु। हरये नमः। श्रुतं वा? आम् समीचीनं। धन्यवादः। मम पुनः अत्यन्तम् अत्र डिस्टर्ब